श्री चर माला मंत्र शनैश्चरमालामन्त्रस्तोत्रम् ॐ नमो भगवते शनैश्चराय मंदगतये सूर्यपुत्राय महाकालाग्निसदृशाय कृशदेहाय गृध्रासनाय नीलरूपाय चतुर्भुजाय त्रिनेत्राय नीलाम्बरधराय नीलमालाविभूषिताय धनुराकारमण्डले प्रतिष्ठिताय काश्यपगोत्रात्मजाय माणिक्यमुक्ताभरणाय छायापुत्राय सकलमहारौद्राय सकलजगद्भयङ्कराय पङ्गुपादाय क्रूररूपाय देवासुरभयङ्कराय सौरये कृष्णवर्णाय स्थूलरोमाय अधोमुखाय नीलभद्रासनाय नीलवर्णरथारूढाय त्रिशूलधराय सर्वजनभयङ्कराय मन्दाय दं शं नं मं हुं रक्ष रक्ष मम शत्रून्नाशय नाशय सर्वपीडानाशय नाशय विषमस्तशनैश्चरान् सुप्रीणय सुप्रीणय सर्वज्वरान् शमय शमय समस्तव्याधीन्मोचय मोचय मां रक्ष रक्ष समस्त दुष्टग्रहान् भक्षय भक्षय भ्रामय भ्रामय त्रासयत्रासय बन्धय बन्धय उन्मादयोन्मादय दीपयदीपय तापय तापय सर्वविघ्नान् चिन्दिचिन्दि डाकिनी शाकिनी भूतवेतालयक्षरक्षो गन्धर्वग्रहान् ग्रासय ग्रासय भक्षय भक्षय दह दह पच पच हन हन विदारय विदारय ॐ शं नं मं ह्रां फं हुं शनैश्चराय नीलाभ्रवर्णाय नीलमेखलाय सौनये नमः इति श्रीशनैश्चरमालामन्त्रः